हरिः ओम्। अथ श्रीमद्भागवते महापुराणे नवमस्कन्धे नवमोऽध्यायः। श्रीशुक उवाच अंशुमांश्च तपस्तेपे गङ्गानयनकाम्यया कालं महान्तं नाशक्नोत् ततः कालेन संस्थितः दिलीपस्तत्सुतस्तद्वद् अशक्तः कालमेवान् भगीरथस्तस्य पुत्रस्तेपे स सुमहत्तपः दर्शयामास तं देवी प्रसन्ना वरदास्मिते इत्युक्तस्वमभिप्रायं शशंसावनतो नृपः कोऽपि धारयिता वेगं पतन्त्या मे महीतले अन्यथा भूतलं भित्त्वा नृपयास्ये रसातलम् किं चाहं न भुवं यास्ये नरामय्यामृजन्त्यघं मृजामि तदघं कुत्र राजंस्तत्र विचिन्त्यताम्। भगीरथ उवाच साधवो न्यासिनः शान्ता ब्रह्मिष्ठा लोकपावनाः हरन्त्यघं तेङ्गसङ्गात् तेष्वास्ते ह्यगभिद्धरिः धारयिष्यति ते वेगं रुद्रस्त्वात्मा शरीरिणां यस्मिन्नोतमितं प्रोतं विश्वं शाटीव तन्तुषु इत्युक्त्वा स नृपो देवं तपसा तोषयच्छिवं कालेनाल्पीयसा राजन् तस्यैषः समतुष्यत तथेति राज्ञा विहितं सर्वलोकहितः शिवः दधारावहितो गंगां पादपूत जलां हरेः भगीरथस्य राजर्षिर्निन्ये भुवन पावनीं यत्र स्वपितॄणां देहा भस्मीभूता स्म शेरते रथेन वायुवेगेन प्रयान्तमनुधावति देशान् पुनन्ति निर्दग्धान् आसिञ्चत् सगरात्मजान् यज्जलस्पर्शमात्रेण ब्रह्मदण्ड हतापि सगरात्मजादिवं जग्मुः केवलं देहभस्मभिः भस्मीभूताङ्गसङ्गेन स्वर्याता सगरात्मजाः किं पुनः श्रद्धया देवीं ये सेवन्ते द्रुतव्रताः न ह्येतत्परमाश्चर्यं स्वर्धुन्या यदि होदितम् अनन्तचरणाम्भोज प्रसूताया भवच्छिदः सन्निवेश्य मनो यस्मिन् श्रद्धया मुनयो मलाः त्रैगुण्यं दुस्त्यजं हित्वा सद्यो यातास्तदात्मताम् श्रुतो भगीरथा जज्ञे तस्य नाभो परोऽभवत् सिन्धुद्वीपस्ततस्तस्माद् अयुतायुस्ततो भवत् ऋतुपर्णो नलसखो योऽश्वविद्यामयान्नलात् दत्त्वाक्षहृदयं चास्मै सर्वकामस्तु तत्सुतः ततः सुदासस्तत्पुत्रो मदयन्ती पतिर्नृप आहुर्मित्रसहं यं वै कल्माशाङ्घ्रिमुत क्वचित् वसिष्ठशापाद् रक्षो भूदनपत्यस्वकर्मणां राजोवाच किं निमित्तो गुरोः शाप सौदासस्य महात्मनः एतद्वेदितुमिच्छामः कथ्यतां नरहो यदि। श्रीशुक उवाच सौदासो मृगयां किञ्चिच्चरन् रक्षो जगानः मुमोच भ्रातरं सोऽथ गतः प्रतीचिकीर्षया स चिन्तयन्नघं राज्ञः सूदरूपधरो गृहे गुरवे भोक्तुकामाय पक्त्वा निन्येन रामिषम् परिवेक्ष्यमाणं भगवान् विलोक्या भक्ष्यमञ्जसा राजानमपशत् क्रुद्धो रक्षो एवं भविष्यसि रक्षकृतं तद्विदित्वा चक्रे द्वादशवार्षिकं सोऽप्ययोऽञ्जलिना दाय गुरुं शप्तुं समुद्यतः
वारितो मदयन्त्यापो रुशति पादयोर्जहौ दिशस्वमवनीं सर्वं पश्यन् जीवमयं नृपः राक्षसं भावमापन्नाः पादे कल्माशतां गतः व्यवायकाले ददृशे वनूको दंपती द्विजौ क्षुधार्तो जगृहे विप्रं तत्पत्न्याः कृतार्थवत् क्षुधार्तो जगृहे विप्रं तत्पत्न्याः कृतार्थवत् न भवान् राक्षसः साक्षात् इक्ष्वाकूणां महारथः मदयन्त्याः पतिर्वीर नाधर्मं कर्तुमर्हसि देहि मे पत्यकामाया अकृतार्थं पतिं द्विजं देहोऽयं मानुषो राजन् पुरुषस्याखिलार्थदः तस्मादस्य वधो वीर सर्वार्थवध उच्यते एष हि ब्रह्मणो विद्वांस्तपःशीलगुणान्वितः आरिरादेशुर्ब्रह्म महापुरुषसंज्ञितं सर्वभूतात्मभावेन भूतेष्वन्तर्हितं गुणैः सोऽयं ब्रह्मर्षिवर्यस्ते राजर्षि प्रवराद्विभो कथमर्हति धर्मज्ञ वधं पितुरिवात्मजः तस्य साधोरपापस्य भ्रूणस्य ब्रह्मवादिनः कथं वधं यथा बभ्रोर्मन्यते कथं वदं यथा बभ्रोर्मन्यते सन्मतो भवान् यद्ययं क्रियते भक्षस्तर्हि मां खादपूर्वतः न जीविष्ये विना येन क्षणं च मृतकं यथा एवं करुणभाषिण्या विलपन्त्यानाथवत् व्याघ्रपशुमिवाखादत् सौदासः शापमोहिताः ब्राह्मणी वीक्ष्य दिदिशुं पुरुषादेन भक्षितं शोचयन्त्यात्मानमुर्वेशम् अशपत् कुपिता सती यस्मान्मे भक्षितः पाप कामार्तायाः पतिस्त्वया तवापि मृत्युराधानादकृतः प्रज्ञदर्शितः एवं मित्रसहं शप्त्वा पतिलोकपरायण तदस्थीनि समिद्धेग्नौ प्रास्य भर्तुर्गतिं गता विशापो द्वादशाब्दान्ते मैथुनाय समुद्यतः विज्ञाय ब्रह्मणि शापं महिष्या स निवारितः ततो ऊर्ध्वं स तत्याज स्त्रीसुखं कर्मणा प्रजाः वसिष्ठस्तदनुज्ञातो मदयन्त्यां प्रजामधात् सा वै सप्तसमागर्भमबिभ्रन्नव्यजायत जग्नेश्मनोदरं तस्याः सोष्मकस्तेन कथ्यते अश्मकान्मूलको जग्ने यस्त्रीभिः परिरक्षितः नारी कवचे इत्युक्तो निक्षत्रे मूलको भवत् ततो दशरथस्तस्मात् पुत्र इडविडस्ततः राजा विश्वसहो यस्य खट्वाङ्गश्चक्रवर्त्यभूत् यो देवैरर्थितो दैत्यानवधीत् युधि दुर्जयः मुहूर्तमायुर्ज्ञात्वैत्य स्वपुरं सन्ददे मनः न मे ब्रह्मकुलात् प्राणाः कुलदैवान्न चात्मजाः न श्रियो न मही राज्यं न दाराश्चातिवल्लभाः न बाल्येऽपि मतिर्मह्यम् अधर्मे रमते क्वचित् नापश्यमुत्तमश्लोकाद् अन्यत् किञ्चन वस्त्वहं देवैः कामवरो दत्तो मह्यं त्रिभुवनेश्वरैः न वृणे तमहं कामं भूतभावनभावनः ये विक्षिप्तेन्द्रियधियो देवास्ते तद्हृदि स्थितं न विन्दन्ति प्रियं शश्वदात्मानं किमुतापरे अथेष माया रचितेषु संगम गुणेषु गन्धर्वपुरोपमेषु रूढं प्रकृत्यात्मनि विश्वकर्तुर्भावेन हित्वा तमहं प्रपद्ये इति व्यवसितो बुद्ध्या नारायण गृहीतया
हित्वान्यभावमज्ञानं ततः स्वं भावमाश्रितः यत्तद्ब्रह्म परं सूक्ष्मम् अशून्यं शून्यकल्पितं भगवान् वासुदेवेति यं गृह्णन्ति सात्वताः। हरिः ओम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे सूर्यवंशानुवर्णने नवमोऽध्यायः। श्रीकृष्णार्पणमस्तु।